श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। येन वेदान्तविध्येयम् उद्धृता वेदसागरात् अर्धदशश्लोकी न भूमिर्न तोयं न तेजो न वायुः न खं नेन्द्रियं वा न तेषां समूहः। अनैकान्तिकत्वात् सुषुप्त्यैकसिद्धः तदेको वसिष्ठः शिवः केवलोऽहम्। न वर्णा समाचारधर्मा न मेधारणाढ्यान योगादयोऽपि अनात्माश्रयाहं ममाध्यासहानात् तदेको वसिष्ठः शिवः केवलोऽहम्। न माता न पिता वा न देवा न लोक न वेद न यज्ञ न तीर्थं ब्रुवन्ति। सुषुप्तौ निरस्तात् शून्यात्मकत्वात् तदेको वसिष्ठः शिवः केवलोऽहम्। न साङ्ख्यं न शैवं न तत्पाञ्चरात्रं न जैनं न मीमांसकादेर्मतं वा विशिष्टानुभूत्या विशिद्धात्मकत्वात् तदेको वसिष्ठः शिवः केवलोऽहम्। न चोर्ध्वं न चादो न चान्तर्न बाह्यं न मचं न तिर्यं न पूर्वापरादिक् वियद्व्यापकत्वा न खण्डैकरूप तदेको वसिष्ठः शिवः केवलोऽहम्। न शुक्लं न कृष्णं न रक्तं न पीतं न कुब्जं न पीनं न ह्रस्वं न दीर्घम् अरूपं तथा ज्योतिराकारकत्वात् तदेको वसिष्ठः शिवः केवलोऽहम्। न शास्ता न शास्त्रं न शिष्यो न शिक्षा न च त्वं न चाहं न चायं प्रपञ्चः स्वरूपावबोधो विकल्पा सहिष्णुः तदेको वसिष्ठः शिवः केवलोऽहम्। न जाग्रन्न मे स्वप्नको वा सुषुप्तिः न विश्वो न वा तैज सह प्राज्ञको वा अविद्यात्मकत्वात् त्रयाणां तुरीयः तदेको वसिष्ठः शिवः केवलोऽहम्। अपिव्यापकत्वात् हि तत्त्वप्रयोगात् स्वतः सिद्धभावात् धनन्याश्रयत्वात् जगत्तुच्छमेतत् समस्तं तदन्यत् तदेको वसिष्ठः शिवः केवलोऽहम्। न चैकं तदन्यत् द्वितीयं कुतश्चात् न वा केवलत्वं न चाकेवलत्वं न शून्यं न चाशून्यमद्वैतकत्वात् कथं सर्ववेदान्त सिद्धं ब्रवीमि कथं सर्ववेदान्त सिद्धं ब्रवीमि।